अथ श्रीनारायणकवचं राजोवाच। यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोनीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवा धयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातराव्यात् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषैर्हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते
विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिन्धि निष्पिन्ध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं शतचन्द्रछादय दिशामघोनां हरपापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षुर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य स्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुजक्षयः गगनानन्यपतत् सद्यः स विमानो ह्यवाक्षिराः शबालखिल्यवचनादस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्च तक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेशुरान् श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः अमृतसञ्जीवनस्तोत्रम् अथापरमहं वक्षे मृतसञ्जीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्याः कष्टसाध्याश्च महारोगा भयङ्कराः शीघ्रं नश्यन्ति पठनादस्यायुश्च प्रवर्धते शाकिनी डाकनी दोषाः कुदृष्टिग्रहशत्रुजाः
प्रेतवेतालयक्षोत्था बाधा नश्यन्ति चाखिलाः दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गजविकाराणि विलीयन्तेऽस्य पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवृद्धये चैतत् स्तोत्रं परममद्भुतं बालग्रहाभिभूतानां बालानां सुखदायकं सर्वारिष्टहरं चैतद्बलपुष्टिकरं परं बालानां जीवनायैतत् स्तोत्रं दिव्यं सुधोपमं मृतवत्सत्त्वहरणं चिरजीवित्वकारकं महारोगाभिभूतानां भयव्याकुलितात्मनां शर्वाधिव्याधिहरणं भयघ्नममृतोपमम् अल्पमृत्युश्चापमृत्युः पाठादस्य प्रणश्यति जलाग्निविषशस्त्रारिनखिशृङ्गिभयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनं प्रदं महारोगहरं नृणामल्पमृत्युहरं परं बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठादस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् आयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्पिषा हविषा वापि संयावेनाथ भक्तितः दशांशमानतो होमं कुर्यात् सर्वार्थसिद्धये अथ स्तोत्रं नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलरक्षकाय नमो नमस्ते सकलार्तिहर्त्रे नमो नमस्ते विरुजप्रकर्त्रे नमो नमस्तेऽखिलविश्वधर्त्रे नमो नमस्तेऽखिललोकभर्त्रे सृष्टं देवचराचरं जगदितं ब्रह्मस्वरूपेण ते सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते संसेच्यामृतशीकरैर्हरमहारेष्टं चिरां जीवय यो धन्वन्तरिसंज्ञया निगदितः चिराब्धितो निःसृतो हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत् आयुर्वेदमरीरचन्द्ररतरुजां नाशाय सत्वं मुदा संसेच्यामृतशीकरैर्हरमहारेष्टं चिरं जीवय स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पाययति स्म यः सुरगणान् पीयूषमत्युत्तमम् चक्रे दैन्यगणान् सुधाविरहितान् सम्मोह्य स त्वं मुदा संसेच्यामृतशीकरैर्हरमहारेष्टं चिरां जीवय चाक्षुषोदधिसप्लावा भूवेदपझसा कृते सिञ्चामृतकणैश्चिरं जीवय जीवय
पृष्ठमन्दरनिर्घूर्णनिद्राक्षकमठाकृते सिञ्चामृतकणैश्चिरं जीवय जीवय याञ्चाक्षलबलित्रासमुक्तनिर्जरवामन सिञ्चामृतकणैश्चिरं जीवय जीवय धरोद्धारहिरण्याक्षघातक्रोडाकृते प्रभो सिञ्चामृतकणैश्चिरं जीवय जीवय भक्तत्रासविनाशात्तचण्डत्वनृहरे विभो सिञ्चामृतकणैश्चिरं जीवय जीवय क्षत्रियारण्यसञ्छेदकुठारकररेणुक सिञ्चामृतकणैश्चिरं जीवय जीवय रक्षो राजप्रतापाब्धिशोषणाशुगराघव सिञ्चामृतकणैश्चिरं जीवय जीवय भूभारासुरसन्दोहकालाग्नेरुक्मिणीपते सिञ्चामृतकणैश्चिरं जीवय जीवय वेदमार्गरतार्नर्ह बिभ्रान्त्यै बुद्धरूपधृक् सिञ्चामृतकणैश्चिरं जीवय जीवय कलिवर्णाश्रमास्पष्टधर्मर्धैकल्किरूपभाक् सिञ्चामृतकणैश्चिरं जीवय जीवय असाध्याः कष्टसाध्या ये महारोगा भयङ्कराः छिन्दितानासु चक्रेण चिरं जीवय जीवय अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान् भिन्धि गदाघातैश्चिरं जीवय जीवय अहं न जाने किमपि त्वदन्यत् समाश्रयेनाथ पदाम्बुजं ते कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयाम् त्वमेव तातो जननी त्वमेव नाथश्च त्वमेव बन्धुः विद्याधनागारकुलं त्वमेव सर्वं मम देवदेव न मे पराधं प्रविलोकय प्रभो पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते दयालुतातेऽवतु सर्वदास्मान् अहह विस्मरनाथ च मां सदा करुणया निजया परिपूरितः भुवि भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै दह कृपया त्वं व्याधिजालं विशालं हर करवालं चाल्पमृत्योः करालं निजजनपरिपालं त्वां भजे भावयालं कुरु बहुकालं जीवितं मे सदालं न यत्र धर्माचरणं च दानमृतं न यागो न च विष्णुचर्चा न पितृगो विप्रवरामरार्चा स्वल्पायुषस्तत्र जना भवन्ति क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशयच्छ्रौं आमारोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा अस्य धारणतो जापादल्पमृत्युः प्रशाम्यति गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परम् 150 शक्त्या अथवा 25 पुस्तकानां दुजेभ्यस्तु दद्या दीर्घायुषाप्तये भूर्जपत्रे विलिख्येदं कंठे वा बाहुमूलके सन्धारयेद्गर्भरक्षा बालरक्षा च जायते सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजं भयं नासेत् तथा प्रेतादिजं भयं मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रं मृतवत्सत्त्वनाशनम् अल्पमृत्युहरं स्तोत्रं मृतवत्सत्त्वनाशनम् श्री सुदर्शन संहितांतर्गतम् अमृतसञ्जीवनस्तोत्रं सम्पूर्णम् वरदराजस्तोत्रम् श्रीगणेशाय नमः। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः
तुण्डीरमण्डलोल्लासितापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यवज्जनपोषकः सर्गस्थित्युपसंहारकारी सुगुणवारिधिः हरिर्हस्तगिरीशानो हृत्प्रणतदुष्कृतः तत्त्वरूपत्वष्टकृतकाञ्चीपुरवराश्रितः ब्रह्मरब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगाभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वार्तिको नघः यथोक्तकारिनामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्यपुण्यकोटिविमानगः वाणीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमाल्लाविराजितः शङ्खचक्रलसत्पाणिः शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवं श्रीनारदपुराणान्तर्गतं वरदराजस्तोत्रं सम्पूर्णम्। अथ श्रीनारायणकवचं राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोनीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा धयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात्
द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातराव्यात् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषैर्हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषैन्यमाशु कक्षं यथा वातसखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाचविप्रग्रहघोरदृष्टीन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं शतचन्द्रछादय द्विषामघोनां हर पापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षुर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुजक्षयः
गगनानन्यपतत् सद्यः सविमानो ह्यवाक्षिराः शबालखिल्यवचनादस्ति न्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्च तक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। अमृतसञ्जीवनस्तोत्रम् अथा परमहं वक्षे मृतसञ्जीवनम् स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्याः कष्टसाध्याश्च महारोगा भयङ्कराः शीघ्रं नश्यन्ति पठनादस्यायुश्च प्रवर्धते शाकिनी डाकिनी दोषाः कुदृष्टिग्रहशत्रुजाः प्रेतवेतालयक्षोत्था बाधा नश्यन्ति चाखिलाः दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गजविकाराणि विलीयन्तेऽस्य पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवृद्धये चैतत् स्तोत्रं परममद्भुतं बालग्रहाभिभूतानां बालानां सुखदायकं सर्वारिष्टहरं चैतद्बलपुष्टिकरं परं बालानां जीवनायैतत् स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्त्वहरणं चिरजीवित्वकारकं महारोगाभिभूतानां भयव्याकुलितात्मनां शर्वाधिव्याधिहरणं भयघ्नममृतोपमम् अल्पमृत्युश्चापमृत्युः पाठादस्य प्रणश्यति जलाग्निविषशस्त्रारि नखिशृङ्गिभयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनं प्रदं महारोगहरं नृणामल्पमृत्युहरं परं बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठादस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् आयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्पिषा हविषा वापि संयावेनाथ भक्तितः दशांशमानतो होमं कुर्यात् सर्वार्थसिद्धये अथ स्तोत्रम् नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलरक्षकाय नमो नमस्ते सकलार्तिहर्त्रे नमो नमस्ते विरुजप्रकर्त्रे नमो नमस्तेऽखिलविश्वधर्त्रे नमो नमस्तेऽखिललोकभर्त्रे सृष्टं देवचराचरं जगदितं ब्रह्मस्वरूपेण ते सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते संसेच्यामृतशीकरैर्हरमहारेष्टं चिरां जीवय
यो धन्वन्तरिसंज्ञया निगदितः चेराब्धितो निःसृतो हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत् आयुर्वेदमरीरचन्द्ररतरुजां नाशाय स त्वं मुदा संसेच्यामृतशीकरैर्हरमहारिष्टं चिरं जीवय स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पाययति स्म यः सुरगणान् पीयूषमत्युत्तमम् चक्रे दैन्यगणान् सुधाविरहितान् सम्मोह्य स त्वं मुदा संसेच्यामृतशीकरैर्हरमहारिष्टं चिरं जीवय चाक्षुषोदधिसप्लावा भुवेदपजसा कृते सिञ्चामृतकणैश्चिरं जीवय जीवय पृष्ठमन्दरनिर्घूर्णनिद्राक्षकमठाकृते सिञ्चामृतकणैश्चिरं जीवय जीवय याञ्चाक्षलबलित्रासमुक्तनिर्जरवामन सिञ्चामृतकणैश्चिरं जीवय जीवय धरोद्धारहिरण्याक्षघातक्रोडाकृते प्रभो सिञ्चामृतकणैश्चिरं जीवय जीवय भक्तत्रासविनाशात्तचण्डत्वनृहरे विभो सिञ्चामृतकणैश्चिरं जीवय जीवय क्षत्रियारण्यसञ्छेदकुठारकररेणुक सिञ्चामृतकणैश्चिरं जीवय जीवय रक्षो राजप्रतापाब्धिशोषणाशुगराघव सिञ्चामृतकणैश्चिरं जीवय जीवय भूभारासुरसन्दोहकालाग्नेरुक्मिणीपते सिञ्चामृतकणैश्चिरं जीवय जीवय वेदमार्गरतार्नर्ह बिभ्रान्त्यै बुद्धरूपधृक् सिञ्चामृतकणैश्चिरं जीवय जीवय कलिवर्णाश्रमास्पष्टधर्मर्धैकल्किरूपभाक् सिञ्चामृतकणैश्चिरं जीवय जीवय असाध्याः कष्टसाध्या ये महारोगा भयङ्कराः छिन्दितानासु चक्रेण चिरं जीवय जीवय अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान् भिन्धि गदाघातैश्चिरं जीवय जीवय अहं न जाने किमपि त्वदन्यत् समाश्रयेनाथ पदाम्बुजं ते कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयां त्वमेव तातो जननी त्वमेव नाथश्च त्वमेव बन्धुः विद्याधनागारकुलं त्वमेव सर्वं मम देवदेव न मे पराधं प्रविलोकय प्रभो पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते दयालुता तेऽवतु सर्वदास्मान् अहह विस्मरनाथ च मां सदा करुणया निजया परिपूरितः भुवि भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्योः करालं निजजनपरिपालं त्वां भजे भावयालं कुरु बहुकालं जीवितं मे सदालं न यत्र धर्माचरणं च दानमृतं न यागो न च विष्णुचर्चा न पितृगो विप्रवरामरार्चा स्वल्पायुषस्तत्र जना भवन्ति। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय श्रौं आमारोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा
अस्य धारणतो जापादल्पमृत्युः प्रशाम्यति गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परम् 150 शक्त्या अथवा 25 पुस्तकानां दुजेभ्यस्तु दद्या दीर्घायुषाप्तये भूर्जपत्रे विलिख्येदं कंठे वा बाहुमूलके सन्धारयेद् गर्भरक्षा बालरक्षा च जायते सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजं भयं नासेत् तथा प्रेतादिजं भयम् मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रं मृतवत्सत्त्वनाशनम् अल्पमृत्युहरं स्तोत्रं मृतवत्सत्त्वनाशनम् श्री सुदर्शन संहितांतर्गतम् अमृतसञ्जीवनस्तोत्रं सम्पूर्णम् वरदराजस्तोत्रम् श्रीगणेशाय नमः। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासितापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यवज्जनपोषकः सर्गस्थित्युपसंहारकारी सुगुणवारिधिः हरिर्हस्तगिरीशानो हृत्प्रणतदुष्कृतः तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः ब्रह्मरब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगाभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वार्तिको नघः यथोक्तकारिनामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्यपुण्यकोटिविमानगः वाणीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमाल्लाविराजितः शङ्खचक्रलसत्पाणिः शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीनारदपुराणान्तर्गतं वरदराजस्तोत्रं सम्पूर्णम्। अथ श्रीनारायणकवचं राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा तथायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्
स्थलेषु मायावटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोनीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् शनत्कुमारो वतु कामदेवा धयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातराव्यात् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषैर्हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र एषः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथ प्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं शतचन्द्रछादय दिशामघोनां हरपापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया
तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षुर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य स्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुजक्षयः गगनानन्यपतत् सद्यः स विमानो ह्यवाक्षिराः शबालखिल्यवचनादस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्च तक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। अमृतसञ्जीवनस्तोत्रम् अथा परमहं वक्षे मृतसञ्जीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्याः कष्टसाध्याश्च महारोगा भयङ्कराः शीघ्रं नश्यन्ति पठनादस्यायुश्च प्रवर्धते शाकिनी डाकनी दोषाः कुदृष्टिग्रहशत्रुजाः प्रेतवेतालयक्षोत्था बाधा नश्यन्ति चाखिलाः दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गजविकाराणि विलीयन्तेऽस्य पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवृद्धये चैतत् स्तोत्रं परममद्भुतं बालग्रहाभिभूतानां बालानां सुखदायकं सर्वारिष्टहरं चैतद्बलपुष्टिकरं परं बालानां जीवनायैतत् स्तोत्रं दिव्यं सुधोपमं मृतवत्सत्त्वहरणं चिरजीवित्वकारकं महारोगाभिभूतानां भयव्याकुलितात्मनां शर्वाधिव्याधिहरणं भयघ्नममृतोपमम् अल्पमृत्युश्चापमृत्युः पाठादस्य प्रणश्यति जलाग्निविषशस्त्रारि नखिशृङ्गिभयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनं प्रदं महारोगहरं नृणामल्पमृत्युहरं परं बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठादस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् आयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्पिषा हविषा वापि संयावेनाथ भक्तितः दशांशमानतो होमं कुर्यात् सर्वार्थसिद्धये अथ स्तोत्रम् नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजेश्वराय
नमो नमो मुक्तिवरप्रदाय नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलरक्षकाय नमो नमस्ते सकलार्तिहर्त्रे नमो नमस्ते विरुजप्रकर्त्रे नमो नमस्तेऽखिलविश्वधर्त्रे नमो नमस्तेऽखिललोकभर्त्रे सृष्टं देवचराचरं जगदितं ब्रह्मस्वरूपेण ते सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते संसेच्यामृतसीकरैर्हरमहारेष्टं चिरं जीवय यो धन्वन्तरिसंज्ञया निगदितः चिराब्धितो निःसृतो हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत् आयुर्वेदमरीरचन्द्ररतरुजां नाशाय सत्वं मुदा संसेच्यामृतसीकरैर्हरमहारेष्टं चिरं जीवय स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पाययति स्म यः सुरगणान् पीयूषमत्युत्तमम् चक्रे दैन्यगणान् सुधाविरहितान् सम्मोह्य स त्वं मुदा संसेच्यामृतसीकरैर्हरमहारेष्टं चिरं जीवय चाक्षुषोदधिसप्लावा भूवेदपजसा कृते सिञ्चामृतकणैश्चिरं जीवय जीवय पृष्ठमन्दरनिर्घूर्णनिद्राक्षकमठा कृते सिञ्चामृतकणैश्चिरं जीवय जीवय याञ्चाक्षलबलित्रासमुक्तनिर्जरवामन सिञ्चामृतकणैश्चिरं जीवय जीवय धरोद्धारहिरण्याक्षघातक्रोडाकृते प्रभो सिञ्चामृतकणैश्चिरं जीवय जीवय भक्तत्रासविनाशात्तचण्डत्वनृहरे विभो सिञ्चामृतकणैश्चिरं जीवय जीवय क्षत्रियारण्यसञ्छेदकुठारकररेणुक सिञ्चामृतकणैश्चिरं जीवय जीवय रक्षो राजप्रतापाब्धिशोषणाशुगराघव सिञ्चामृतकणैश्चिरं जीवय जीवय भूभारासुरसन्दोहकालाग्नेरुक्मिणीपते सिञ्चामृतकणैश्चिरं जीवय जीवय वेदमार्गरतार्नर्ह बिभ्रान्त्यै बुद्धरूपधृक् सिञ्चामृतकणैश्चिरं जीवय जीवय कलिवर्णाश्रमास्पष्टधर्मर्धैकल्किरूपभाक् सिञ्चामृतकणैश्चिरं जीवय जीवय असाध्याः कष्टसाध्याये महारोगा भयङ्कराः छिन्दितानासु चक्रेण चिरं जीवय जीवय अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान् भिन्धि भिन्धि गदाघातैश्चिरं जीवय जीवय अहं न जाने किमपि त्वदन्यत् समाश्रयेनाथ पदाम्बुजं ते कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयाम् त्वमेव तातो जननी त्वमेव नाथश्च त्वमेव बन्धुः विद्याधनागारकुलं त्वमेव सर्वं मम देवदेव न मे पराधं प्रविलोकय प्रभो पराधसिन्धोश्च दयानिधिस्त्वं
तातेन दुष्टोऽपि सुतः सुरक्षते दयालुतातेवतु सर्वदास्मान् अहह विस्मरनाथ च मां सदा करुणया निजया परिपूरितः भुवि भवान् यदि मे नहि रक्षकः कथमहो मम जीवनमत्र वै दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्योः करालं निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं न यत्र धर्माचरणं च दानमृतं न यागो न च विष्णुचर्चा न पितृगो विप्रवरामरार्चा स्वल्पायुषस्तत्र जना भवन्ति क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय क्षौम आमारोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा अस्य धारणतो जापादल्पमृत्युः प्रशाम्यति गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं 150 शक्त्या अथवा 25 पुस्तकानां दुजेभ्यस्तु दद्या दीर्घायुषाप्तये भूर्जपत्रे विलिख्येदं कंठे वा बाहुमूलके सन्धारयेद्गर्भरक्षा बालरक्षा च जायते सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजं भयं नासेत् तथा प्रेतादिजं भयं मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रं मृतवत्सत्त्वनाशनम् अल्पमृत्युहरं स्तोत्रं मृतवत्सत्त्वनाशनम् श्री सुदर्शन संहितांतर्गतम् अमृत संजीवन स्तोत्रं संपूर्णम् वरदराज स्तोत्रम् श्री गणेशाय नमः। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासितापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यवज्जनपोषकः सर्गस्थित्युपसंहारकारी सुगुणवारिधिः हरिर्हस्तगिरीशानो हृत्प्रणतदुष्कृतः तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः ब्रह्मरब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगाभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वार्तिको नघः यथोक्तकारिनामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्यपुण्यकोटिविमानगः वाणीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमाल्लाविराजितः शङ्खचक्रलसत्पाणिः शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवं श्रीनारदपुराणान्तर्गतं वरदराजस्तोत्रं सम्पूर्णम्।